श्रीगणेशाय नमः। अथ श्री सूर्य स्तोत्र। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुः स्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं। त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि। क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता। होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः। ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः। सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः। निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु। श्रीसूर्यदेवार्पणमस्तु। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुः स्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः।
त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु श्रीसूर्यदेवार्पणमस्तु। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नां धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु श्रीसूर्यदेवार्पणमस्तु। देवा ऊचुः
नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुः स्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं। त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि। क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता। होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः। ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः। सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः। निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु। श्रीसूर्यदेवार्पणमस्तु। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुः स्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं। त्वदंशुभिरिदं स्पृष्टं
सर्वं संजायते शुचि क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु श्रीसूर्यदेवार्पणमस्तु। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नां धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं संजायते शुचि क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु श्रीसूर्यदेवार्पणमस्तु। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नां धामवते नमः ज्ञानैकधामभूताय
निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरी हेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं। त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि। क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता। होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः। ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः। सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः। निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु। श्रीसूर्यदेवार्पणमस्तु। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुः स्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरी हेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं। त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि। क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता। होमदानादिको धर्मो नोपकाराय जायते।
तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु श्रीसूर्यदेवार्पणमस्तु। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नां धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु श्रीसूर्यदेवार्पणमस्तु। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नां धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी
स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु श्रीसूर्यदेवार्पणमस्तु। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नां धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यजुंसेतानि चान्यतः सकलानि च सामानि
निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु श्रीसूर्यदेवार्पणमस्तु।